श्रीगुरुभ्यो नमः। ॐ नमो नारायणाय। नारायणीयम् अथ सप्तदशं दशकम्। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा। अन्या सुनीतिरिति भर्तुरनाधृता सा त्वामेव नित्यमगतिः शरणं गताभूत्। अङ्केऽपि सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शंसा। आकर्ण्यसोऽपि भगवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते। ताते विषण्णहृदयेन गरीङ्गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन नित्ये कठोरतपसा किल पञ्चमासान्। तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत्करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीनमतेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः। त्वद्दर्शनप्रमदभारतरङ्गितं दृग्भ्यान्निमग्नमिव रूपरसायनेते तुष्टोषमाणमवगम्य कपोलदेशे सम्पृष्टवानसिधरेण तथाधरेण। तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीयभावं राजञ्चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम्। इत्योचिषित्त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः। यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनोक्त्या शान्त्या प्रसन्नहृदया धनदातुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा। अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन्ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधिस्त्वं वातालयाधिपनिरुन्धि ममावयौघान्। इति श्रीमन्नारायणीये ध्रुवचरितं नाम सप्तदशं दशकं समाप्तं। नारायणखिलगुरो भगवन्नमस्ते। गुरुभ्यो नमः।